मित्राणि नमस्कारः। दशमकक्ष्यायाः मणिका संस्कृताभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं चतुर्थाभ्यासस्य च भागं पठामः। अस्मिन् भागे वयं तल् इति प्रत्ययं पठामः। तल् इति प्रत्ययेन भाववाचकसंज्ञापदानि निर्मीयन्ते। यथा मानवस्य भावः मानवता इति। मानवता इति भाववाचकपदं वर्तते। अधुना एतं श्लोकं पठामः। वाचि सरसता, हृदि निर्मलता, व्यवहारे सज्जनता, भाति सतां प्रकृतौ प्रिया, शृणुरे रमणीया मानवता। अत्र भिन्नवर्णेन लिखितानि पदानि कानि सन्ति? अत्र भिन्नवर्णेन लिखितानि पदानि एतानि सन्ति: सरसता, निर्मलता, सज्जनता, मानवता च। ध्यानेन पश्यन्तु, एतेषु पदेषु तल् इति प्रत्ययः वर्तते। तल् प्रत्ययस्य प्रयोगः संज्ञाविशेषणशब्दैः सह क्रियते। यदा तल् इति प्रत्ययस्य प्रयोगः संज्ञाविशेषणशब्दैः सह भवति, तदा तल् स्थाने ता इति प्रयुज्यते। यथा सरस तल् इति। अत्र सरस इति विशेषणपदम् अस्ति, अतः तल् स्थाने ता इति भवति। ता इति योजनेन सरसता इति भाववाचकपदस्य निर्माणं भवति। एवमेव निर्मल तल् निर्मलता, सज्जन तल् सज्जनता, मानव तल् मानवता। तायोगेन निर्मितशब्दस्य रूपाणि स्त्रीलिङ्गे लतावत् चलन्ति। तल् प्रत्यययोगेन भाववाचकसंज्ञापदानि निर्मीयन्ते। यथा सुन्दरता, मधुरता, क्रूरता, कोमलता इत्यादयः। अधुना अधः मञ्जूषायां प्रदत्तैः शब्दैः सह तल् प्रत्ययं संयोज्य यथोचितं रिक्तस्थानानि पूरयामः। अत्र वाक्येषु रिक्तस्थानानि प्रदत्तानि सन्ति। एतेषु रिक्तस्थानेषु मञ्जूषायां प्रदत्तशब्दैः सह तल् प्रत्ययं संयोज्य यत् पदं निर्मीयते तत् पदं पूरयामः। मञ्जूषायाम् एतानि पदानि वर्तन्ते: क्रूर, चञ्चल, दक्ष, स्वच्छ, उष्ण, निर्धन, रमणीय इति। वाक्यं यथा तु सदैव निन्दनीया एव भवति। अस्मिन् वाक्ये क्रूर इति पदम् उचितं वर्तते, यतोहि लोके क्रूरजनः निन्दनीयः भवति। अतः क्रूर इति पदेन सह तल् इति प्रत्ययं संयोज्य पदं भवति क्रूरता इति। क्रूरता इति पदं रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति: क्रूरता तु सदैव निन्दनीया एव भवति। तल् प्रत्ययस्य रूपाणि स्त्रीलिङ्गे भवन्ति। तायोगेन निर्मितशब्दस्य रूपाणि स्त्रीलिङ्गे लतावत् चलन्ति इति अस्माभिः पूर्वमेव पठितं खलु? एवमेव अग्रे अपि अनुसरणीयम्। प्रथमं वाक्यं वर्तते: अग्नेः शीतकाले रोचते। अत्र उष्ण इति पदम् उचितम्, यतोहि अग्नेः तापः उष्णः भवति। अतः उष्ण इति पदेन सह तल् इति प्रत्ययं संयोज्य पदं भवति उष्णता। उष्णता इति पदं रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति: अग्नेः उष्णता शीतकाले रोचते। द्वितीयं वाक्यं वर्तते: दुःखदायिनी भवति। अत्र निर्धन इति पदम् उचितं वर्तते,
निर्धन इति पदेन सह तल् इति प्रत्यययोजनेन किं पदं भवति? निर्धन इति पदेन सह तल् इति प्रत्यययोजनेन निर्धनता इति पदं भवति। अतः निर्धनता इति पदं रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति निर्धनता दुःखदायिनी भवति। तृतीयं वाक्यं वर्तते गृहस्य आनन्ददायिनी भवति। अत्र स्वच्छ इति पदम् उचितं भवति। स्वच्छ इति पदेन सह तल् इति प्रत्ययस्य योजनेन किं पदं भवति? स्वच्छ इति पदेन सह तल् इति प्रत्यययोजनेन स्वच्छता इति पदं भवति। अतः स्वच्छता इति पदं रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति गृहस्य स्वच्छता आनन्ददायिनी भवति। चतुर्थं वाक्यं वर्तते प्रकृतेः मनोरमा अस्ति। अस्मिन् वाक्ये रमणीया इति पदम् उचितं भवति। रमणीया इति पदेन सह तल् इति प्रत्ययस्य योजनेन किं पदं भवति? रमणीया इति पदेन सह तल् इति प्रत्यययोजनेन रमणीयता इति पदं भवति। अतः रमणीयता इति पदं रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति प्रकृतेः रमणीयता मनोरमा अस्ति। पञ्चमं वाक्यं वर्तते मनसः वानरस्य इव भवति। अस्मिन् वाक्ये चञ्चला इति पदम् उचितं वर्तते। चञ्चला इति पदेन सह तल् इति प्रत्ययस्य योजनेन किं पदं भवति? चञ्चला इति पदेन सह तल् इति प्रत्यययोजनेन चञ्चलता इति पदं भवति। अतः चञ्चलता इति पदं रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति मनसः चञ्चलता वानरस्य इव भवति। अन्तिमं वाक्यं वर्तते गणितविषये अशोकस्य प्रशंसनीया वर्तते। अस्मिन् वाक्ये दक्ष इति पदम् उचितं भवति। दक्ष इति पदेन सह तल् इति प्रत्ययस्य योजनेन किं पदं भवति? दक्ष इति पदेन सह तल् इति प्रत्यययोजनेन दक्षता इति पदं भवति। अतः दक्षता इति पदं रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति गणितविषये अशोकस्य दक्षता प्रशंसनीया वर्तते। एवमेव एतेषु पदेषु अपि तल् प्रत्ययः वर्तते। मृदु तल् मृदुता, शुष्क तल् शुष्कता, जन तल् जनता, मूर्ख तल् मूर्खता, सुन्दर तल् सुन्दरता, वीर तल् वीरता, मनुष्य तल् मनुष्यता, दुर्जन तल् दुर्जनता, प्रिय तल् प्रियता, धीर तल् धीरता, पशु तल् पशुता, हीन तल् हीनता, पूर्ण तल् पूर्णता, गुरु तल् गुरुता इति। मित्राणि, अस्माभिः अधीतं यत् तल् प्रत्ययस्य प्रयोगः संज्ञाविशेषणशब्दैः सह क्रियते। तल् स्थाने ता प्रयुज्यते। तायोगेन निर्मितशब्दस्य रूपाणि स्त्रीलिङ्गे लतावत् चलन्ति। तल् योगेन भाववाचकसंज्ञापदानि निर्मीयन्ते इति। एवं चतुर्थाभ्यासस्य षष्ठः भागः समाप्तः। अग्रिमे भागे पुनः मिलामः। धन्यवादः।